ओम नमः शंडिकाये। त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कार स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानोचार्या विशेषतः त्वमेव सा त्वं सावित्री त्वं देव जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्सन्त्ये च सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संभृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं हि सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्री त्वमीश्वरी त्वं हृस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टि सदा तुष्टिस्त्वं शान्ति क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शंखिनी चापिनी बाण भुषंडी परिधायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्वति सुंदरी परापराणां परमा त्वमेव परमेश्वरी यच्च किंचित् क्वचित् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्ति सा त्वं किं सूयसे मया यया त्वया जगत् स्रष्टा जगत् पाताति यो जगत् सोऽपि निद्रावशं नीत कस्मां स्तोतुमीहेश्वरः विष्णो शरीर ग्रहणामहमीशान एव च कारितास्ते यतो तस्मां कस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावे स्वैरुदारे देवि संस्तुता मोहयैतो दुराधर्षावसुरो मधुकैटभौ प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतो महासुरो शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टुवो प्रणति नम्र शिरोधरांसा वाग्मी प्रहर्ष कुलकोद्गमचारु देहाः देव्या यया ततमिदं जगदात्मशक्त्या निःशेष देवगण शक्ति समूह मूर्त्या ताम् अम्बिकाम् अखिल देव महर्षि पूज्याम् भक्त्या नतास्मविद धातु शुभानि सानः यस्या प्रभावमतुलं भगवान् अनन्तो ब्रह्मा हरश्च नहि वक्तुम् अलं बलं च सा चण्डिका अखिल जगत् परिपालनाय नाशाय चाशुभ भयस्य मतिं करोतु या श्री स्वयं सुकृतिनां भुवनेश्वर लक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजन प्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवि विश्वं किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चाति वीर्यमसुरक्षय कारि भूरि किं चाहवेषु चरितानि तवाति यानि सर्वेषु देव सर सुरदेव गणादिकेषु हेतु समस्त जगतां त्रिगुणापि दोषे न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतम् अव्याकृता हि परमा प्रकृति स्वमाद्या यस्या समस्त सुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहासि वै पितृगणस्य च तृप्ति हेतुर् उच्चार्यसे त्वमत एव जनैस्वधा च या मुक्तिर्हेतुरविचिन्त्य महाव्रता च अभ्यस्यसे सुमियतेन्द्रिय तत्त्वसारै मोक्षार्थिभिर्मुनिरिवस्त समस्त दोषै विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलर्यजुषां निधानम् उद्गीतरम्यपदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्तां च सर्वजगतां परमार्थिहन्त्री मेधासि देवि विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीकैटभारिहृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं हृतमप्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रुकुटीकरालमुद्यशशाङ्कसदिशच्छभियन्यसद्यः प्राणान्मुमोच महिषस्तदतीव चित्रं कैजीव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतद नैव यदस्तमेतद् नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां तेषां यशां सन्न च सीदति धर्मवर्गः धन्यास्त एव निभृतात्मज भृत्य दारा येषां सदाभ्युदय भवती प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्माणि अत्यद्रुतं प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च ततो भवती प्रसादात् लोकत्रयेऽपि फलदाननु देवि तेन दुर्गे स्मिता हरसि भीतिमशेषजन्तो स्वस्थै स्मिता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि कात्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता
जुगतुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापम् संग्राम मृत्युमधिगम दिवं प्रयान्तु मत्वेति नूनम हितान् विनिहंसि देवि दृष्ट्वैव न किं न भवति प्रकरोति भस्म सर्वासुरा नरिषु यत्प्रहिणोषि शस्त्रम् लोकान् प्रयान्तु इव वोपिः शस्त्रपूता इत्थं मतिर्भवति तेष्वपि तेति साध्वी खड्गा प्रभा निकर विस्फुरणैस्ततोग्रैः शूलाग्र कान्तिनिव हेन दृशोऽसुराणाम् यन्नागता विलयमंशुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतविचन्तमतुल्यमन्नैः वीर्यं च हन्तृहृतदेव पराक्रमाणां वैरीष्वपि प्रकटितैव तया त्वेत्थं केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समर निष्ठुरता च दृष्टा त्वयैव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीता दिवं रिपुगणाभयमप्यपास्तम् अस्माकं मुन्मदसुरारि भवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टे घण्टास्वनेन न पाहि चापज्यानीस्वनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य चोत्तरस्यां तथेश्वरी सोम्यानि यानि रूपानि त्रैलोके विचरन्ति ते यानि चाप्त्यर्थघोराणि तैरक्षांस्मां सदा भुवं खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ॐ नमः शण्डिकायै नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृते भद्रायै नियता प्रणतास्मतां रौद्रायै नमो तीर्थ्यायै गौर्यै धात्रे नमो नमः ज्योत्स्नायै चेन्दुरूपिण्ये सुखायै सततं नमः कल्याणै प्रणतावृद्धै सिद्धै कुर्मो नमो नमः नैऋत्ये भूभृतं लक्ष्मै शर्वाणै ते नमो नमः दुर्गायै दुर्गापारायै सारायै सर्वकारिण्यै ख्यातै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतस्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शम्भिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनत्वविधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या
भूतेषु सर्वं तस्यै व्याप्तिदेव्यै नमो नमः। इति रूपेण या कृष्णमेतद्व्याप्य सिता जगत् नमस्ते।